पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्षणं कुर्याम विश्वं शान्तिसमन्वितम्। नमो नमः। मम नाम रविशङ्करः। अहं शान् रमोन् नगर संस्कृतकेन्द्रस्य कार्यकर्ता अस्मि। सर्वेभ्यः शङ्करजयन्ती शुभाशयाः। अद्यतनविशेषकार्यक्रमे भवतां सर्वेषां हार्दं स्वागतं व्याहरामि। आदौ क्युपतिनो संस्कृतकेन्द्रस्य कार्यकर्त्रीं श्रीलक्ष्मीं भगवत्पादान् उद्दिश्य स्तवनगीतम् एकं गीतं गातुम् आह्वयामि। नमस्ते। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि नमामि भगवत्पादशङ्करं लोकशङ्करम् नमामि भगवत्पादशङ्करं लोकशङ्करं भज रे लोकगुरुं मनुजा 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 भज रे लोकगुरुं आर्याम्बा मुख पंकजभानि आर्याजानि पदाम्बुजभृङ्गम् आर्याम्बा मुख पंकजभानि आर्याजानि पदाम्बुजभृङ्गम् नित्य अनित्य विवेचन चतुरं नित्य अनित्य विवेचन चतुरं सत्याद्वय चिन्तन निरतं सत्याद्वय चिन्तन निरतं भज रे लोकगुरुं मनुजा भज रे लोकगुरुं मनुजा भज रे लोकगुरुं दण्डकमण्डलु मण्डितपाणि पण्डितपामरवन्दितपादं दण्डकमण्डलु
पाणिम् पण्डितपामर वन्दितपादम् शङ्करमाश्रिता जनमन्दारं शङ्करमाश्रिता जनमन्दारं किङ्करभारती तीर्थसुसेव्यं किङ्करभारती तीर्थसुसेव्यं भज रे लोकगुरुं मनुजा भज रे लोकगुरुं मनुजा भज रे लोकगुरुं धन्यवादः। धन्यवादः श्रीलक्ष्मी। अद्य शङ्करजयन्त्या सह अन्ताराष्ट्रियमातृदिनोत्सवः अपि आचर्यते। सर्वेभ्यः मातृदेवताभ्यः शुभाशयान् वितनोमि। अमुं विषयं पुरस्कृत्य प्रीमान् केन्द्रस्य कार्यकर्तारं श्रीनिवासमहोदयम् एकं गीतं गातुं निवेदयामि। अम्बा कुटुम्बस्य नेत्रं जगदम्बा प्रपञ्चस्य मूलम्। अम्बा कुटुम्बस्य नेत्रं जगदम्बा प्रपञ्चस्य मूलम्। जगदम्बा प्रपञ्चस्य मूलम्। प्रियजननी जीवदायिनी प्रियवादिनी प्रियदर्शिनी। प्रियजननी जीवदायिनी प्रियवादिनी प्रियदर्शिनी दोषनाशिनी बलवर्धिनी। दोषनाशिनी बलवर्धिनी ज्ञानवाहिनी देवरूपिणी। ज्ञानवाहिनी देवरूपिणी। अम्बा कुटुम्बस्य नेत्रं जगदम्बा प्रपञ्चस्य मूलम्। प्रियजननी प्रचोदिनी भयतारिणी ऐक्यदायिनी। प्रियजननी प्रचोदिनी भयतारिणी ऐक्यदायिनी दुःखनाशिनी संतोषिणी। दुःखनाशिनी संतोषिणी जीवपोषिणी उद्धारिणी। जीवपोषिणी उद्धारिणी। अम्बा कुटुम्बस्य नेत्रं जगदम्बा प्रपञ्चस्य मूलम्। जगदम्बा प्रपञ्चस्य मूलम्। प्रियजननी वात्सल्यरूपिणी द्वेषमर्दिनी प्रेमवर्धिनी। प्रियजननी वात्सल्यरूपिणी द्वेषमर्दिनी प्रेमवर्धिनी मार्गदर्शिनी जयदायिनी। मार्गदर्शिनी जयदायिनी सर्वाणि दुर्गतिनिवारिणी। सर्वाणि दुर्गतिनिवारिणी। अम्बा कुटुम्बस्य नेत्रं जगदम्बा प्रपञ्चस्य मूलम्। जगदम्बा
प्रपञ्चस्य मूलम् अम्बा कुटुम्बस्य नेत्रम् अम्बा अम्बा जगदम्बा। ధన్యవాదः శ్రీనివాసమहोदय। जननी जन्मभूमिश्च स्वर्गादपि गरीयसी इति उच्यते खलु। अतः शुभे दिनेऽस्मिन् भारतमातुः अपि संस्मरणम् एकवारं कुर्मः। अट्लाण्टा नगरतः श्यामला भगिनीम् आह्वयामि एकं गीतं गातुम्। जयति जयति भारत माता बुधगीता, जयति जयति भारत माता बुधगीता, जयति जयति भारत माता बुधगीता, निखिल मतावन निरत नत जन सुहिता, निखिल मतावन निरत नत जन सुहिता, जयति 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 जयति, अगणित गुणशीला अति दयालवाला, अगणित गुणशीला अति दयालवाला, प्रकटित शुभजाला पतित प्राणलोला, प्रकटित शुभजाला पतित प्राणलोला, अगणित गुणशीला अति दयालवाला, प्रकटित शुभजाला पतित प्राणलोला, जयति जयति भारत माता बुधगीता, निखिल मतावन निरत नत जन सुहिता, जयति जयति जयति, सकल जीव समता साधु साधु विदिता, सकल जीव समता साधु साधु विदिता, अखिल लोक प्रथिता परमानंद समुदिता, अखिल लोक प्रथिता परमानंद समुदिता, जयति जयति भारत माता बुधगीता, निखिल मतावन निरत नत जन सुहिता, निखिल मतावन निरत नत जन सुहिता, जयति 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 जयति। अग्रे अद्यतन भाषणकार्यक्रमस्य वक्तुः परिचयं कारयितुं ग्रीन्वील् संस्कृतकेन्द्रस्य कार्यकर्त्रीं भुवना भगिनीं निवेदयामि। नमस्ते। अद्य अस्माकं सौभाग्यं यत् भगवत्पादकृतिषु प्रधानानि वेदान्तप्रमेयानि इत्यस्मिन् विषये अस्मान् बोधयितुं श्रीमान् कार्तिकशर्मवर्यः समागतः अस्ति। अयं महोदयः सम्प्रति भारते केरलराज्ये कोच्चिनगरे चिन्मयविश्वविद्यापीठे उपाध्यापकत्वेन कार्यरतः अस्ति। मेड्रास् संस्कृत कालेज् तः अद्वैतवेदान्ते स्नातकपदवीं स्नातकोत्तरपदवीं च प्राप्य तत्रैव पुनः पारम्परिकपठनमपि समापितवान् डॉक्टर के.एस्. महेश्वरनम्बूदिरिवर्याणां मार्गदर्शनेन। तदूर्ध्वं तेनाली महापरीक्षायामपि उत्तीर्णतां प्राप्तवान् अद्वैतवेदान्ते। सः डॉक्टर के.ई. देवनाथन् वर्याणाम् अधीने तर्कशास्त्रस्य, महामहोपाध्यायः डॉक्टर मणि द्राविड शास्त्री वर्याणाम् अधीने प्रगतस्तरीय वेदान्तग्रन्थानां च पठनम् अकरोत्। बहुषु वाक्यार्थसदस्सु कार्यशालासु च भागमूढवान् अयं महोदयः। 2019 तमे वर्षे शृङ्गगिरिमठाधीशैः सुवर्णाङ्गुलीयकेन
तस्मिन्नेव वर्षे काञ्चीमठेन अद्वैतवेदान्तरत्नबिरुदेन 2021 तमे वर्षे इंडिक अकाडेमी द्वारा अद्वैतवेदान्त विद्वन्मणि बिरुदेन 2022 तमे वर्षे शृङ्गगिरिमठेन विद्यानिधि पुरस्कारेण च सभाजितः एषः महोदयः। स्वागतं महोदय। भवतः भाषणं श्रोतुं वयं सर्वे उत्सुकाः स्मः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। श्री गुरुभ्यो नमः। अत्र उपस्थितेभ्यः सर्वेभ्यः श्रोतृभ्यः मम सविनयं नमस्काराः विनिवेद्यन्ते। अस्मिन् सन्दर्भे मया भगवत्पादकृतिषु प्रधानानि वेदान्तप्रमेयानि इत्यस्मिन् विषये भाषणं कर्तव्यमस्ति मया। एवं मया मम भाषणं बुद्धौ संकल्पितमस्ति। आदौ मम शीर्षकस्य कः अर्थः इत्येतत् मया वक्तव्यमस्ति। अस्य च विषयस्य अवगमे अस्मिन् काले का प्रसक्तिः वर्तते। अयं विषयः मया इतः परं यः विषयः प्रस्तूयते, यः विषयः उच्यते, तस्य विषयस्य अवगमः किमर्थम् अपेक्षितः अस्ति अस्माकम् इत्येतत् मया तदुत्तरम् उच्यते। अनन्तरं मया साक्षात् वेदान्तप्रमेयानि प्रधानानि कानि वर्तन्ते इत्येतत् मया प्रतिपादनीयमस्ति। अनन्तरं यदा इमानि वेदान्तप्रमेयानि यदा अवगम्यन्ते तदानीं सामान्यजनस्य मनसि आशङ्काद्वयं भवितुमर्हति। अनयोः आशङ्कयोः परिहारः मया कर्तव्यः इति चिन्त्यते। तदुत्तरञ्च शाङ्करग्रन्थान् पठित्वा, शाङ्करव्याख्यानानि पठित्वा केषाञ्चित् भ्रान्तिः दृश्यमाना वर्तते अद्वैतवेदान्तविषये। तत्र अनेकाः भ्रान्तयः वर्तन्ते चेदपि प्रधानाः काश्चन भ्रान्तयः वर्तन्ते। तासां भ्रान्तीनां निराकरणम् अथवा परिहारः अपि मया कर्तव्यः अस्ति इति स्थितिः। इदं सर्वम् एकेन सामान्यजनेनापि अवगन्तव्यः विषयः इति मया चिन्त्यते, न केवलं शास्त्रकारेण किन्तु ये आस्तिकमहाजनाः, ये आस्तिकाः वर्तन्ते, ये अद्वैतवेदान्तम् अङ्गीकुर्वन्ति, तस्य शास्त्रस्य प्रामाण्यम् अङ्गीकुर्वन्ति, तैः सर्वैः अपि इमे विषयाः ज्ञातव्याः इति मम अभिप्रायः वर्तते। तथा च यथा शास्त्रसंस्कारः येषां नास्ति तैः अपि इदं भाषणं यथा अवगम्येत तथा सरलया भाषया वक्तव्यम् इत्येव मम सङ्कल्पः वर्तते। तथैव अहं यत्नं करिष्ये। अस्तु, एतावदुक्त्वा अहं मम शीर्षकं यत् वर्तते तस्य कः अर्थः इत्येतत् आदौ अहं वदामि। भगवत्पादकृतिषु प्रधानानि वेदान्तप्रमेयानि इति अस्ति शीर्षकम्। अस्माभिः सर्वैः अपि इदं ज्ञायते। शङ्करभगवत्पादैः अनेके ग्रन्थाः विरचिताः सन्ति। तत्र तु प्रसिद्धं प्रधानं च वर्तते प्रस्थानत्रयभाष्यम्। उपनिषदां दशोपनिषदां भाष्यं वर्तते। गीतायाः भाष्यं वर्तते। एवमेव सूत्राणां, ब्रह्मसूत्राणाम् अपि भाष्यं वर्तते। इत्येवं प्रस्थानत्रयभाष्यम् इति यत् प्रसिद्धम्, इदम् अत्यन्तं प्रधानं वर्तते। इदम् अस्माभिः सर्वैः अपि
श्रुतं स्यात्। तद्विना येषां तथा शास्त्राध्ययनं भवितुं नार्हति अथवा आरम्भे एव तथा शास्त्राध्ययनं भवितुं नार्हति तेषां कृते अनेके प्रकरणग्रन्थाः विरचिताः सन्ति। विवेकचूडामणिः इत्यादयः अनेके ग्रन्थाः आचार्यैः विरचिताः वर्तन्ते। प्रकरणग्रन्थाः इति एते ग्रन्थाः निर्दिश्यन्ते। एतांश्च ग्रन्थान् अपि विहाय स्तोत्रग्रन्थाः अपि अनेके ग्रन्थाः भगवत्पादैः विरचिताः सन्ति इति स्थितिः। अस्तु, एवं सामान्यतः विभागं कुर्मः। अत्र इमे सर्वेपि ग्रन्थाः किञ्चित् प्रधानम् अंशं स्वीकृत्य एव इमे सर्वेपि ग्रन्थाः विरचिताः सन्ति। ये विषयाः वर्तन्ते अत्यन्तं प्रधानभूताः, सर्वस्यापि ग्रन्थस्य भगवत्पादैः विरचितस्य मूलभूताः केचन विषयाः वर्तन्ते। ते विषयाः प्रधानाः वर्तन्ते, ये अस्माभिः अवश्यं ज्ञेयाः, प्रकर्षेण ज्ञेयाः, मेयाः। अवश्यं प्रकर्षः नाम अत्यन्तं प्राधान्येन अस्माभिः अवगन्तव्याः केचन विषयाः वर्तन्ते खलु। ते विषयाः एव प्रमेयशब्देन अस्माभिरुच्यते। यथा तस्य शास्त्रस्य प्रमेयम् इति उच्यते। वेदान्तशास्त्रस्य किञ्चित् प्रमेयं, न्यायशास्त्रस्य किञ्चित् प्रमेयं, व्याकरणशास्त्रस्य किञ्चित् प्रमेयम् इत्येवं रीत्या वर्तते। तर्हि तस्मिन् शास्त्रे प्रकर्षेण प्राधान्येन यत् मेयं, ज्ञेयं, ज्ञातव्यमस्ति तदेव प्रमेयम् इति उच्यते। इत्युक्ते प्रधानसिद्धान्ताः इत्यर्थः। तर्हि इमे सिद्धान्ताः अवश्यं ज्ञातव्याः वर्तन्ते। केचन सिद्धान्तास्तु शास्त्राध्ययनेन इव ज्ञातव्याः भवन्ति, परन्तु केचन सिद्धान्तास्तु ये शास्त्राध्ययनं न कुर्वन्ति किन्तु सम्प्रदायपरिपालनं कर्तुं ये इच्छन्ति तैः अपि ज्ञातव्याः केचन विषयाः वर्तन्ते। तर्हि प्रश्नः भवति, यदि स्तोत्रग्रन्थानाम् अपि अध्ययनं यैः कर्तुम् इष्यते तैः अपि इदं किमर्थं ज्ञातव्यं स्यात् इत्यादि मनसि प्रश्नः भवति। इत्युक्ते अस्य विषयस्य का प्रसक्तिः वर्तते इत्ययं संशयः भवितुमर्हति। तत्र मया इदम् एव उच्यते, यदि मया इतः परं वक्ष्यमाणाः ये विषयाः तेषां विषयाणां तथा सम्यक् परिज्ञानं यदि नास्ति तर्हि शास्त्राध्ययनं ये न कुर्वन्ति परन्तु स्तोत्राणाम् अर्थम् अवगन्तुं ये इच्छन्ति, भगवत्पादैः विरचितानां स्तोत्राणां, तेषां स्तोत्राणामपि सम्यक् अवगमः भवितुं नार्हति इत्येव स्थितिः वर्तते। अतः स्तोत्रार्थस्यापि यदि सम्यक् अवगमः यान् विषयान् विना भवितुं नार्हति ते विषयाः मया अत्र सरलया भाषया प्रतिपादयितुम् इष्यन्ते इति स्थितिः वर्तते। तथा च भगवत्पादकृतिषु भगवत्पादैः विरचिताः ये ग्रन्थाः, प्रस्थानत्रयं वा भवतु, प्रकरणग्रन्थो वा भवतु, स्तोत्रग्रन्थो वा भवतु, अथवा अन्ये केचन ग्रन्थाः सन्ति चेत् ते ग्रन्थाः वा भवन्तु, सर्वत्रापि अस्माभिः अवश्यं ज्ञातव्याः केचन प्रधानविषयाः वर्तन्ते। ते प्रधानविषयाः अस्माभिः पूर्वमेव ज्ञातव्याः वर्तन्ते। ते प्रमेयविशेषाः के वर्तन्ते इत्येतत् मया इतः परं प्रस्तूयते। तथा च शीर्षकस्य अर्थः मया उक्तः, अस्य च विषयस्य प्रयोजनं किम् इति एतदपि मया उक्तम् इत्येव अहं चिन्तयामि। इदानीम् अहं साक्षात् विषये प्रविशामि। अत्यन्तं प्रधानं प्रमेयं किम् अस्ति अद्वैतवेदान्तिनाम् अथवा शाङ्करमतम् अनुसरन्ति ये, तेषां सर्वेषाम् अपि अवश्यं ज्ञातव्यः विषयः कः अस्ति इति चेत् ब्रह्मणः अद्वितीयत्वम् एव अत्यन्तं प्रधानभूतः विषयः वर्तते। कः अर्थः अस्ति ब्रह्मणः अद्वितीयत्वम् इति चेत् एवम् अस्माभिः विवक्षितमस्ति। ब्रह्म इति किञ्चित् वर्तते यत् सर्वस्यापि जगतः दृश्यमानस्य कारणं,
इदं यत् जगत्कारणं ब्रह्म इत्यत् सर्वैः अङ्गीक्रियते अथवा सर्वैः आस्तिकैः अङ्गीक्रियते। आस्तिकाः नाम ये वेदप्रामाण्यम् अभ्युपगच्छन्ति ते आस्तिकाः। तर्हि सर्वैः अपि आस्तिकैः अङ्गीक्रियमाणम् इदं यत् ब्रह्मतत्त्वं ब्रह्म इदम् अद्वितीयम् इति वेदान्तिनां सिद्धान्तः वर्तते। अस्तु, अद्वितीयम् इत्यस्य कः अर्थः इति चेत् न विद्यते द्वितीयं वस्तु यस्मिन् तत् अद्वितीयम् इति अयम् अर्थः विवक्षितो भवति। द्वितीयं वस्तु यस्मिन् नास्ति, यदपेक्षया अन्यत् किमपि वस्तु नास्ति तत् वस्तु एव अद्वितीयम् इति शब्देन उच्यते। तर्हि सर्वस्यापि जगतः कारणीभूतं यत् ब्रह्म तत् अद्वितीयं भवति इत्यस्य कः अर्थः इति चेत् ब्रह्मापेक्षया अन्यत् किमपि नास्ति इति अर्थः। अयमेव अस्माकं मुख्यः सिद्धान्तः, मुख्यं प्रमेयं, प्रकर्षेण ज्ञातव्यो विषयः। ब्रह्म अद्वितीयं वर्तते इति। इदमेव शब्दान्तरेणापि उच्यते अस्माभिः, ब्रह्म अद्वैतम् इत्यपि शब्देन उच्यते। न विद्यते द्वैतं यस्मिन् तत् अद्वैतम् इत्यपि शब्देन उच्यते। तथा च ब्रह्म अद्वैतम् अथवा अद्वितीयम् इति वयं यदा वदामः तदानीम् अस्माकं कः अभिप्रायः इति चेत् ब्रह्मापेक्षया अन्यत् किमपि वस्तु नास्ति इति अर्थः। परन्तु इदं श्रूयते यदा तदा झटित्येव अस्माकं क्लेशः भवति। कः क्लेशः भवति? कथं ब्रह्म एकमेव वस्तु विद्यते इति वक्तुं शक्यते? यतोहि ब्रह्मापेक्षया अयं प्रपञ्चः वर्तते खलु, मया दृश्यते। मम चक्षुषा मया अनेके पदार्थाः दृश्यन्ते। घटः दृश्यते, वृक्षः दृश्यते, मम माता, मम शरीरं दृश्यते इति अनेके पदार्थाः मया दृश्यन्ते। तर्हि इमे पदार्थाः सन्ति एव खलु, तर्हि कथं ब्रह्म एकमेव वस्तु अस्ति इति वक्तुं शक्यं? न तावन्मात्रं। पश्यतु, न केवलमहं जगत् पश्यामि, अहं स्वात्मानम् अपि पश्यामि खलु। अहं स्वात्मानं जानामि। किम् अहं ब्रह्म वा? न। ब्रह्म इति वस्तु भवता कीदृशम् उच्यते? ब्रह्म तु सर्वस्यापि जगतः कारणम् इति खलु भवता उच्यते। परन्तु अहं किं सर्वस्यापि जगतः कारणं वा? नास्मि। तथा तु अहं नैव स्वात्मानं नैव तथा अवगच्छामि। सर्वस्यापि जगतः कारणं ब्रह्म कीदृशं स्यात्? सर्वज्ञं स्यात्, सर्वं जानीयात् खलु। यदि सर्वं जानीयात् एव खलु सः एकः सर्वं सृष्टुं शक्नोति। अहं तु किञ्चिज्ञः वर्ते, अल्पज्ञः अस्मि अहं। तर्हि अहं तु जगतः कारणं नैव भवितुमर्हति। यदि जगत्कारणम् अहं स्यां तर्हि अहं तदवश्यम् अवगच्छामि खलु। परन्तु तथा तु नास्ति। अतः अहं तु जगत्कारणं न, अहं तु ब्रह्म न, अहं तु जीवः, संसारी। तर्हि अहम् अपि अन्यः एकः अस्मि। तर्हि पश्यतु, यदा ब्रह्म अद्वितीयम् इति यदा उच्यते तदानीमेव झटिति अस्माकम् अयं क्लेशः भवति। ब्रह्मापेक्षया वस्तुद्वयं वर्तते खलु इति। किम्? एकं वस्तु वर्तते प्रपञ्चः, अपरं वस्तु वर्तते जीवः, अहमेव। तर्हि ब्रह्मापेक्षया न एकं वस्तु किन्तु वस्तुद्वयं, प्रपञ्चः जीवश्च इति वस्तुद्वयं वर्तते इति कृत्वा कथं ब्रह्म अद्वितीयम् इति शङ्का स्यात् एव झटिति। अतः तस्य वयं कथम् उत्तरं वदामः? पश्यतु, ब्रह्म अद्वितीयम् इति अहं यदा वदामि अद्वैती सन्, अथवा शङ्कराचार्याः यदा वदन्ति प्रस्थानत्रयभाष्ये वा, स्तोत्रग्रन्थे वा, प्रकरणग्रन्थे वा, यदि शङ्कराचार्याः वदन्ति
तर्हि शङ्कराचार्याणां कः आशयः इति चेत् ब्रह्मापेक्षया अन्यत् किमपि वस्तु पारमार्थिकं नास्ति इत्यर्थः। पारमार्थिकं वस्तु अन्यत् नास्ति इत्येव शङ्कराचार्याणाम् आशयः। इत्युक्ते ब्रह्म एकं वर्तते, इदं ब्रह्म पारमार्थिकं, ब्रह्मापेक्षया अन्यत् किमपि अस्तु नाम क्लेशः नास्ति, परन्तु तत् पारमार्थिकं तु भवितुं नार्हति इति शङ्कराचार्याणाम् आशयः। तर्हि इदानीं किम् उत्तरम् आगतम् इति चेत् पश्यतु, घटः दृश्यते, पटः दृश्यते, वृक्षः दृश्यते, मम शरीरं दृश्यते, मम माता पिता च दृश्यते, इदं सर्वं दृश्यते चेत् दृश्यते। तर्हि ब्रह्म वा नास्ति, ब्रह्मापेक्षया अन्यदेव, परन्तु तत् न पारमार्थिकम्। ब्रह्मापेक्षया अन्यत् पारमार्थिकम् अस्ति चेदेव खलु क्लेशः। इदं दृश्यमानं सर्वम् अपि न पारमार्थिकं, किन्तु मिथ्याभूतं वस्तु, मिथ्या इति उच्यते। मिथ्या नाम कः अर्थः इति चेत् यद् वस्तुतः नास्ति तन् मिथ्या इति उच्यते। यदा भूतले वयं दूरात् रज्जुं पश्यामः, यदा सन्ध्याकाले प्रकाशः अल्पः अस्ति, किञ्चित् दूरात् वयं रज्जुं पश्यामः भूतले, तदानीम् अयं सर्पः इति भ्रमः भवति खलु। सर्पज्ञानम् अस्ति, परन्तु वस्तुतः तत्र सर्पः अस्ति वा नास्ति, किन्तु अविद्यमानः सर्पः खलु तत्र दृश्यते। तद्वदेव अयं प्रपञ्चः वस्तुतः नास्ति, परन्तु अस्ति इति दृश्यते, तस्मात् इदं मिथ्या इति उच्यते। तर्हि अविद्यमानम् अपि वस्तु यदि अस्ति इति दृश्यते, तर्हि तद् दृश्यमानं यत् वस्तु तद् मिथ्या इति अस्माभिरुच्यते। तथा च सर्वोऽपि प्रपञ्चः अयं मिथ्या वर्तते, तस्मात् तत्तु पारमार्थिकं नास्ति इति कृत्वा न क्लेशः। अस्तु, प्रपञ्चस्य विषये एवम् अस्तु नाम जीवानां विषये का गतिः? यतोहि जीवाः तु वयं वर्तामहे एव खलु। तत्र अस्तु कथञ्चित् प्रपञ्चः मिथ्या इति तु अङ्गीकुर्मः, परन्तु अहं तु न मिथ्या खलु। तर्हि अहं यः अस्मि पारमार्थिकः जीवः, सः अहं ब्रह्मापेक्षया भिन्नः अस्मि एव। तथा च ब्रह्मभिन्नस्य मम जीवस्य विद्यमानत्वात् कथं ब्रह्म एकमेव पारमार्थिकं वस्तु अस्ति इति वक्तुं शक्यम् इति प्रश्नस्य किं समाधानम् उच्यते? पश्यतु, तत् सत्यं, भवान् तु अस्ति कश्चन जीवः, परन्तु भवान् तु वस्तुतः ब्रह्म इव इति समाधानं क्रियते। इत्युक्ते जीवब्रह्मैक्यम् अस्माभिः अङ्गीक्रियते इत्याशयः। इत्युक्ते ब्रह्मापेक्षया अन्यत् पारमार्थिकम् अस्ति चेदेव खलु क्लेशः। भवान् तु पारमार्थिकः अस्ति, परन्तु भवान् तु ब्रह्मापेक्षया भिन्नो न, तर्हि क्लेशः नास्ति। अतः ब्रह्मापेक्षया तु भवान् जीवः भिन्नो नास्ति, प्रपञ्चश्च दृश्यमानः मिथ्या चेत् इदानीं पश्यतु, ब्रह्मापेक्षया अन्यत् किमपि नास्ति पारमार्थिकम् इति अयम् अर्थः लभ्यते। प्रपञ्चस्तु मिथ्या, जीवस्तु ब्रह्म इव। तथा च ब्रह्म अद्वितीयम् इति वदतः अथवा ब्रह्म अद्वैतम् इति वदतः आचार्यस्य आशयः कः इति चेत् तैः अंशद्वयम् अङ्गीक्रियते इति आशयः। दृश्यमानं सर्वम् अपि जगत् मिथ्या इति एकः अंशः, एकं प्रमेयं। द्वितीयं प्रमेयं किं? जीवब्रह्म ऐक्यम् इति द्वितीयं प्रमेयम्। तर्हि यः ब्रह्मणः अद्वितीयत्वम् अङ्गीकरोति इति प्रमेयं यः अङ्गीकरोति, तेन अतिरिक्तं प्रमेयद्वयम् अवश्यम् इदं प्रमेयद्वयम् अङ्गीकर्तव्यं। किं?
जगतः ब्रह्म तु सत्यम् इति स्वीकर्तव्यं, तदपेक्षया जगत् मिथ्या, सर्वमपि जगत् मिथ्या इति स्वीकर्तव्यं, जीवब्रह्मणोः ऐक्यम् अपि स्वीकर्तव्यम् इति आशयः। अहं पुनः वदामि, ब्रह्म अद्वितीयम् इत्यस्य कः आशयः? ब्रह्मापेक्षया अन्यत् किमपि पारमार्थिकं नास्ति, किन्तु ब्रह्म इव पारमार्थिकम् इति खलु आशयः। तर्हि तेन अंशत्रयम् आगतम्। एकं तु ब्रह्म पारमार्थिकम् इति एकं प्रमेयं, जगत् मिथ्या इति द्वितीयं प्रमेयं, जीवब्रह्मणोः ऐक्यम् इति तृतीयं प्रमेयम्। तर्हि ब्रह्म अद्वितीयम् इति प्रमेयम् अङ्गीक्रियते चेत् इदं त्रयमपि अवश्यं भवता स्वीकर्तव्यम् इति आयाति। तर्हि एतत् त्रयं भगवत्पादैः अङ्गीक्रियते। अत्र अहं प्रसङ्गात् इदम् अपि वदामि, यदि जीवब्रह्मैक्यं यदि अस्माभिः स्वीक्रियते तर्हि अन्यदपि अस्माभिः स्वीकर्तव्यमस्ति। किं तत् इति चेत् सर्वात्मैक्यम् इत्युक्ते सर्वेषां जीवानां परस्परम् ऐक्यम् इति आशयः। इत्युक्ते पश्यतु, यदि एकैकः अपि जीवः यदि ब्रह्मापेक्षया अभिन्नः स्यात् तर्हि सर्वेपि जीवाः परस्परम् अभिन्नः स्यात् खलु। अतः यदि जीवानां परस्परम् ऐक्यं नास्ति तर्हि कथम् एतेषां जीवानां ब्रह्मापेक्षया ऐक्यं स्यात् एकैकस्य जीवस्य? नैव स्यात् खलु। अतः जीवब्रह्मैक्यं यदि अङ्गीक्रियते तर्हि अस्माभिः अतिरिक्तं किम् अङ्गीकर्तव्यमस्ति? सर्वात्मैक्यम् अङ्गीकर्तव्यमस्ति। तथा च इदमपि अयमपि चतुर्थः अंशः अस्माभिः अङ्गीकर्तव्यः इति आशयः। तथा च इदानीम् अंशचतुष्टयम् अस्माभिः अङ्गीक्रियते। यदि ब्रह्म अद्वितीयम् इति मुख्यं प्रमेयं वयं स्थापयामः, अस्य मुख्यप्रमेयस्य साधनाय, तस्य संरक्षणाय अतिरिक्तं प्रमेयचतुष्टयं प्रधानम् अङ्गीकर्तव्यम्। पुनः वदामि, एकं तु ब्रह्म सत्यम् इति एकं प्रमेयं, जगन्मिथ्या इति अपरं प्रमेयं, जीवब्रह्मैक्यम् इति तृतीयं, सर्वात्मैक्यम् इत्यपि चतुर्थम् इत्यपि मनसि स्थापयतु। तथा च इदम् अंशचतुष्टयम् अस्माभिः अवश्यम् अङ्गीकर्तव्यम् इति आशयः वर्तते। अत्र इदम् अवगन्तुं शक्यते, इदम् अपि मया अत्र वक्तव्यमस्ति। अस्तु, इदं कथं ज्ञायते इति प्रश्नस्तु वर्तते खलु। इत्युक्ते ब्रह्म सत्यं वर्तते, जगन्मिथ्या वर्तते, जीवब्रह्मणोः ऐक्यं वर्तते, सर्वेषां जीवानाम् ऐक्यं वर्तते इति कथम् अस्माभिरवगम्यते? इदं सर्वम् अस्ति चेत् एव ब्रह्म अद्वितीयं भवति इति तु अहम् अङ्गीकरोमि, परन्तु इदम् अस्य एतादृशस्य अंशस्य साधने प्रमाणम् अस्ति वा इति पृष्टे तत्र इदमेव उत्तरं वर्तते। तत्र उपनिषद्वाक्यानि तत्र प्रमाणानि वर्तन्ते। उपनिषद्वाक्यानि एव इमान् सर्वान् अपि अंशान् बोधयन्ति, उपनिषद्वाक्यान्येव बोधयन्ति। यथा ब्रह्मणः अद्वितीयत्वं बोधयति छान्दोग्ये विद्यमानम् एकं श्रुतिवाक्यं, सदेव सौम्ये दमग्र आसीत् एकमेव अद्वितीयम् इति साक्षात् श्रुतिः वदति। अद्वैतं चतुर्थं मन्यन्ते इति माण्डूक्यश्रुतिः कथयति। अतः अद्वितीयत्वं श्रुत्या एव उक्तं। ब्रह्म सत्यम् इति तु सत्यं ज्ञानम् अनन्तं ब्रह्म इति तैत्तरीयश्रुतिः वदति। जगन्मिथ्या इति नेहनानास्ति किञ्चन इत्यादि श्रुतिवाक्यं कथयति। तत्त्वमसि इत्यादि महावाक्येन जीवब्रह्मणोः ऐक्यमुच्यते। तथा च इमे सर्वे अपि ये प्रमेयविशेषाः भगवत्पादैः अङ्गीकृताः, स्तोत्रग्रन्थेषु तत्र तत्र तैः उपनिबद्धाः, रहस्यरूपेण तत्र तत्र उपनिबद्धाः एतैः इमे विषयाः। इमे सर्वेपि विषयाः वस्तुतस्तु उपनिषदि एव प्रतिपादिताः वर्तन्ते। तर्हि उपनिषदि प्रतिपादितान् इमान् प्रमेयविशेषान् प्रमेयविशेषचतुष्टयं मया उक्तं खलु। अत्यन्तं प्रधानम् इदं
प्रमेयचतुष्टयं स्वीकृत्य एव भगवत्पादैः स्तोत्रग्रन्थाः विरचिताः वर्तन्ते इति अस्माभिरवगन्तव्यं। तथा च इदं प्रमेयचतुष्टयं सर्वदा अस्माकं मनसि अपेक्षितमस्ति। यदा वयं स्तोत्रग्रन्थानां श्रवणं वा पाठं वा वयं यदा कुर्मः तदानीम् इदं प्रमेयविशेषचतुष्टयम् अवश्यं मनसि स्थापनीयं वर्तते इति स्थितिः वर्तते। तथा च मया प्रधानानि प्रमेयानि कानि इति मया सामान्यतः उक्तमस्ति। अस्य एतादृशप्रमेयविशेषचतुष्टये किं प्रमाणम् इति पृष्टे उपनिषद्वाक्यम् एव तत्र प्रमाणं भवति। उपनिषदेव इदम् अस्माकं कृते उपदिशति इत्यपि मया उक्तं। परन्तु इदं यदा श्रूयते तदानीं झटित्येव अस्माकम् एवं कश्चन सन्देहः भवति। कः सन्देहः इति चेत् यदि जगन्मिथ्या तर्हि अस्माकं व्यवहारः सर्वोऽपि कथम् उपपद्यते इति एकः प्रश्नः झटित्येव आयाति। कः आशयः इति चेत् अत्र प्रसिद्धः एकः आक्षेपः क्रियते वेदान्तिनाम् उपरि। पश्यतु, भवता सर्वम् अपि जगत् मिथ्या इति उच्यते। तर्हि यदि सर्वं मिथ्या तर्हि भवतः शरीरम् अपि मिथ्या। भवतः कदाचित् बुभुक्षा जायते खलु, क्षुत् यदा भवति, क्षुत् भवति, तत् क्षुत् अपि इदानीं मिथ्या इत्येव वक्तव्यम्। इत्युक्ते क्षुत् यदि भवति उदरे तदानीम् अस्माकं भोजनेच्छा भवति, बुभुक्षा भवति, भोक्तुम् इच्छा भवति। भोक्तुम् इच्छा यदा भवति तदानीं वयं किं कुर्मः? भोजनं कुर्मः। तर्हि किमर्थम् अस्माभिः भोजनं कर्तव्यं? यतोहि भोजनं कदा कर्तव्यं? यदि क्षुद् अस्ति चेत् खलु कर्तव्यं। परन्तु क्षुद् नास्ति। क्षुत् इति कश्चन पारमार्थिकः पदार्थः नास्त्येव खलु। ब्रह्मापेक्षया अन्यत् किमपि वस्तु पारमार्थिकं नास्ति इति खलु भवतां सिद्धान्तः वर्तते। तथा च इदानीं यदि जगत् सर्वं मिथ्या चेत् क्षुत् अपि मिथ्या खलु। यतोहि क्षुत् नाम जगदेव खलु। क्षुत् नाम जगति ब्रह्मापेक्षया अन्यदेव खलु क्षुत् यत् भवता अनुभूयते। तर्हि तद् ब्रह्म नास्ति। तर्हि तद् पारमार्थिकं नास्ति। भोजनम् अपि पारमार्थिकं नास्ति। भोजनक्रिया अपि पारमार्थिकी नास्ति। तर्हि इदं सर्वं नैव कर्तव्यं। तथा च क्षुत् यदि नैव पारमार्थिकी तर्हि क्षुद् यदा आगच्छति तर्हि किमर्थं भोजनं कर्तव्यम् इति एकः प्रसिद्धः आक्षेपः क्रियते पूर्वपक्षिणा। तत्र अस्य प्रश्नस्य समाधानाय वेदान्तिनः किम् उत्तरं यच्छन्ति इति चेत् एवम् अत्र वेदान्तिनः उत्तरं यच्छन्ति। पश्यन्तु, अत्र यद्यपि ब्रह्मापेक्षया अन्यत् सर्वम् अपि मिथ्या इति उच्यते तथापि तत् नैव अस्माभिः प्रतीयते इति तु अस्माभिः नोच्यते। किन्तु प्रतीयते नाम ज्ञायते, मया अनुभूयते खलु। तर्हि प्रपञ्चः अनुभूयते। तर्हि मिथ्याभूतः अपि प्रपञ्चः अनुभूयते इति कृत्वा अस्य अनुभवस्य संरक्षणार्थम् अथवा अयम् अनुभवः कथं भवति इति उपपादनाय अस्माभिः किम् अङ्गीकर्तव्यम् इति चेत् किञ्चित् सत्त्वम् अथवा विद्यमानत्वं प्रपञ्चस्यापि अङ्गीक्रियते। मिथ्याभूतस्यापि वस्तुनः विद्यमानत्वं वयम् अङ्गीकुर्मः इति वेदान्तिनः वदन्ति। शङ्करभगवत्पादाः अपि कथितवन्तः। तेषाम् अपि अस्मिन् अंशे तात्पर्यम् अस्ति। तथा च ते किं कथयन्ति इति चेत् वस्तुनः सत्त्वं नाम अस्तित्वम्। अत्र अनेके शब्दाः शास्त्रग्रन्थेषु द्रष्टुं शक्यन्ते। सत्त्वं, सत्ता, अस्तित्वं, विद्यमानत्वम् इति अनेके शब्दाः श्रोतुं शक्यन्ते।
एतेषां शब्दानाम् एकः एव समानः अर्थः इदानीम् अत्र विवक्षितः अस्ति। तर्हि पश्यतु, ब्रह्म अस्ति, प्रपञ्चोऽपि अस्ति, ब्रह्मणः अपि अस्तित्वमस्ति, प्रपञ्चस्यापि अस्तित्वमस्ति, परन्तु अस्तित्वे कश्चन विशेषो वर्तते इति अस्माभिरुच्यते। अस्तित्वे कः विशेषः इति चेत् अस्माभिरुच्यते अस्तित्वं त्रिविधं, वस्तुनः अस्तित्वं त्रिविधं वर्तते। किं किम् इति चेत् पारमार्थिकसत्त्वं, व्यावहारिकसत्त्वं, प्रातिभासिकसत्त्वम् इति अस्तित्वम् अथवा सत्त्वं त्रिविधं वर्तते इति उच्यते। अस्य कः अर्थः इति चेत् पश्यतु, ब्रह्म पारमार्थिकं वर्तते अथवा ब्रह्मणः पारमार्थिकं सत्त्वमस्ति इति वयं यदा वदामः तदानीम् अस्माकं कः आशयः इति चेत् ब्रह्मणः कदापि बाधो न भवति इति उच्यते। ब्रह्मणः कदापि बाधो न भवति। अस्य कः आशयः? बाधो नाम कः अर्थः तस्य इति चेत् एवम् अस्माभिः उदाहरणम् उच्यते। पश्यतु, यदा अस्माकं भूतले रज्जुं दृष्ट्वा अयं सर्पः इति भ्रमः भवति कस्यचित्, सः यदा पार्श्वे गच्छति तदानीं तस्य कीदृशं ज्ञानं जायते? अयं न सर्पः किन्तु रज्जुः एव इति ज्ञानं जायते खलु। इदमेव बाधः इति उच्यते। इत्युक्ते तद् वस्तुतः नास्ति इति निश्चीयते। यत् मया पूर्वं ज्ञातं वस्तु, अनुभूतं वस्तु, तत् वस्तुतः नास्ति इति यत् ज्ञानं, तत् ज्ञानमेव बाधः इति उच्यते। तर्हि रज्जौ सर्पस्य यथा बाधः भवति, नास्तित्वज्ञानं बाधः, नास्ति इति ज्ञानमेव बाधः इति उच्यते। तर्हि रज्जौ यदा सर्पः दृश्यते तदानीं तस्य सर्पस्य यदा बाधः भवति तद्वत् ब्रह्मणः बाधः कदापि न भवति इति अस्माभिरङ्गीक्रियते। कस्मिन्नपि काले, कालत्रये अपि ब्रह्मणः बाधो नास्ति। अतः ब्रह्म पारमार्थिकम् इति उच्यते। अयं प्रपञ्चः कीदृशः अस्ति इति चेत् यावत्पर्यन्तं ब्रह्मज्ञानम् अस्माकं न जायते तावत्पर्यन्तम् अस्माकम् अयं प्रपञ्चः दृश्यते इति उच्यते। तर्हि ब्रह्मज्ञानपर्यन्तम् अयं सर्वोऽपि प्रपञ्चः अनुवर्तते। अतः अयं प्रपञ्चः कीदृशः उच्यते? व्यावहारिकः प्रपञ्चः इति उच्यते। व्यावहारिकः व्यवहारकाले एव वर्तते। यदा अस्माभिः अत्र संसारे वयं यदा संसारे भवामः तत्तद्वस्तु स्वीकृत्य सुखं दुःखं च अनुभवामः, तावत्पर्यन्तम् अयं सर्वोऽपि प्रपञ्चः वर्तते। परन्तु ब्रह्मज्ञानं यदा जायते, यत् ब्रह्म अस्माभिः पूर्वमुक्तं, तादृशस्य ब्रह्मणः ज्ञानं यदा जायते तदानीं तादृशं ब्रह्म यद्वर्तते तत् ब्रह्म तादृशं ब्रह्म यदा ज्ञायते, यदा अस्माकं मोक्षः भवति ब्रह्मज्ञानेन, तदानीम् अयं सर्वोऽपि प्रपञ्चः नैव अस्माभिः द्रष्टुं शक्यते। तथा च सर्वस्यापि प्रपञ्चस्य बाधो भवति इति अस्माभिरङ्गीक्रियते इति स्थितिः वर्तते। अतः अयं सर्वोऽपि प्रपञ्चः व्यावहारिकः अङ्गीक्रियते इति एकं। तृतीयं सत्त्वम् अस्माभिरङ्गीक्रियते। यदा रज्जौ सर्पस्य भ्रमः भवति, यदा रज्जौ सर्पस्य भ्रमः इति मया पूर्वोक्तं स्थलम् उक्तं खलु, तदा यः सर्पः दृश्यते सः सर्पः कीदृशः अस्ति इति चेत् सः सर्पः प्रातिभासिकः इति उच्यते। प्रातिभासिकः इत्यस्य कः अर्थः इति चेत् किञ्चित् कालपर्यन्तमेव तत् तिष्ठति। व्यवहारकाले अपि, व्यवहारकाले विद्यमानम् अपि तद्वस्तु किञ्चित् कालपर्यन्तमेव तिष्ठति, न तु सर्वदा इति उच्यते। यथा रज्जौ सर्पभ्रमः यदा भवति तदानीं सर्पः दृश्यते। अयं सर्पः कियत्पर्यन्तं दृश्यते? रज्जुज्ञानपर्यन्तं दृश्यते।
यदा रज्जुज्ञानं जायते तदानीम् अयं सर्पोऽपि न दृश्यते, सर्पः बाध्यते। तर्हि तस्य सर्पस्य का सत्ता इति उच्यते? प्रातिभासिकी सत्ता। तर्हि अस्माभिः सत्तात्रैविध्यम् अङ्गीक्रियते, शङ्कराचार्यैः अङ्गीक्रियते सत्तात्रैविध्यं, पारमार्थिकसत्त्वं, व्यावहारिकसत्त्वं, प्रातिभासिकसत्त्वम् इति। पारमार्थिकसत्त्वं ब्रह्मणः, व्यावहारिकसत्त्वं प्रपञ्चस्य, प्रातिभासिकसत्त्वं भ्रमस्थले यत् वस्तु अनुभूयते तस्य। अस्तु, अनेन किम् आगतं? कः प्रश्नः कृतः आसीत् पूर्वम् इति चेत्, यदि बुभुक्षा भवति अथवा क्षुद्यता भवति भोजनं किमर्थं कर्तव्यम् इति खलु प्रश्नः आगतः। यदि सर्वमपि मिथ्या तर्हि क्षुदपि मिथ्या, तर्हि किमर्थं भोजनं क्रियते इति चेत् तस्य अस्माभिः इदम् उत्तरम् उच्यते। पश्यतु, क्षुत् इति यद्वस्तु वर्तते तस्याः व्यावहारिकी सत्ता वर्तते। व्यावहारिकं वस्तु तत्, भोजनं व्यावहारिकं वस्तु। तर्हि यावत्पर्यन्तं मम ब्रह्मज्ञानं न जायते तावत्पर्यन्तं मम शरीरं भवत्येव खलु। शरीरं भवति चेत् व्यवहारकाले क्षुदपि भवति, तस्य बाधो न जातः। बाधस्तु कदा भवति? ब्रह्मज्ञानं यदा उत्पद्यते तदा। तर्हि ब्रह्मज्ञानपर्यन्तं क्षुदपि वर्तते खलु, अतः तद् व्यावहारिकमेव वस्तु। अतः व्यावहारिकस्य वस्तुनः बाधो न भवति इति कृत्वा क्षुदपि वर्तते। तर्हि तस्याः क्षुतः निवर्तनार्थं भोजनं व्यावहारिकं कर्तव्यं। तेन किं भवति? मम व्यावहारिकी क्षुन्निवृत्तिः भवति। तर्हि व्यावहारिकक्षुत् यदा भवति व्यावहारिकं भोजनं कर्तव्यं। व्यावहारिकभोजनेन किं भवति? व्यावहारिकी क्षुन्निवृत्तिः भवति इति एवमेव स्थितिः। एवमेव सर्वेषु अपि व्यवहारेषु एवमेव द्रष्टव्यम्। अतः ब्रह्मज्ञानपर्यन्तम् इदं सर्वं वस्तु अस्ति इत्येव अस्माभिः अनुभवितुं शक्यते। अतः एवं रीत्या सत्तात्रैविध्यम् अङ्गीकृत्य अस्य आक्षेपस्य प्रश्नस्य उत्तरं दातव्यमस्ति इति स्थितिः वर्तते। एवमेव अत्र अन्या अपि आशंका अत्र कैश्चित् क्रियते। का आशंका इति चेत् एवम् आशंका भवति, भवतां मते ब्रह्म इदानीम् अद्वितीयम् इति खलु अङ्गीक्रियते। अद्वितीयं ब्रह्म, अद्वितीयं ब्रह्म नाम ब्रह्मापेक्षया अन्यत् किमपि पारमार्थिकं नास्ति इति खलु आशयः। तर्हि ब्रह्मणि गुणाः अपि न सन्ति। ब्रह्मणि न कोऽपि गुणः अङ्गीकर्तुं शक्यते, पारमार्थिकः नास्ति एव खलु। तर्हि यदि पारमार्थिकः कश्चन गुणः यदि ब्रह्मणि नास्ति तर्हि क्लेशः भवति खलु भवतः। यतोहि उपनिषदि बहुत्र ब्रह्मणः गुणाः वर्तन्ते इति उक्तमस्ति। ब्रह्मणः अनेके गुणाः वर्तन्ते। गुणाः नाम धर्माः, धर्माः ये वर्तन्ते ब्रह्मणि विद्यमानाः, ते धर्माः एव गुणशब्देन अत्र उच्यते। इत्युक्ते धर्माः एव अत्र गुणशब्देन उच्यन्ते इति स्थितिः। इत्युक्ते इदानीं ब्रह्मणि तत्र हिरण्यश्मश्रु, ब्रह्मणः श्मश्रु वर्तते, तत् हिरण्मयं। ब्रह्मणः केशः यः वर्तते तत् हिरण्मयकेशः वर्तते इत्यादि रूपेण ब्रह्मणः अनेके गुणाः तत्र उपनिषदि तत्र उक्ताः सन्ति। तर्हि ब्रह्मणः अनेके गुणाः वर्तन्ते। अतः इदं कथं सङ्गच्छते? ब्रह्म सगुणम् इति बहुत्र उपनिषदि उक्तमस्ति। भवता तु निर्गुणं खलु ब्रह्म अङ्गीकर्तव्यं। यतोहि ब्रह्म यदि अद्वितीयं तर्हि अवश्यं ब्रह्म निर्गुणम् इति लभ्यते। यतोहि ब्रह्मापेक्षया अन्यत् किमपि पारमार्थिकं नास्ति। तर्हि ब्रह्मणि गुणाः अपि पारमार्थिकाः न सन्ति। तर्हि ब्रह्म निर्गुणम् इति खलु भवतः पक्षः आयाति। तदानीं क्लेशः भवति, यतोहि ब्रह्म सगुणम् इति उपनिषदि एव उक्तमस्ति इति एकः क्लेशः। तावन्मात्रं न, पश्यतु, पुराणेषु बहुत्र विष्णुः, ब्रह्मा, महेश्वरः इति रूपेण
सगुणम् अपि ब्रह्म उक्तमस्ति तर्हि ब्रह्मादि सगुण ईश्वराः तत्र उक्ताः सन्ति तर्हि कथं निर्गुणत्वं स्यात् निर्गुणत्वं कथं वक्तुं शक्यते इति एकः प्रश्नः वर्तते। अत्र एवं समाधानम् उच्यते वस्तुतस्तु ब्रह्म निर्गुणम् इत्येव वक्तव्यं परन्तु उपनिषदि ब्रह्म सगुणम् इति कुत्रचित् अवगम्यते कुत्रचित् तथा उक्तमस्ति इति तु सत्यं परन्तु तत् कुतः उक्तम् इति चेत् तत् ब्रह्मणः उपासनार्थं तथा निर्गुणम् अपि ब्रह्म सगुणतया उपासनीयं ब्रह्मणः उपासनार्थम् एव तदुक्तमस्ति तद्गुणप्रतिपादनाय तन्न उक्तं गुणानां प्रतिपादने तात्पर्यं नास्ति केवलं तथा ब्रह्म उपासनीयम् इत्येतावदेव तात्पर्यम् अस्ति तस्मात् सगुणम् अपि सगुणं ब्रह्म नाम गुणेन सह वर्तते इति सगुणं यस्मिन् ब्रह्मणि धर्माः सन्ति तादृशं ब्रह्म अपि उक्तमस्ति इति सत्यं परन्तु तत्सर्वं वस्तुतः नास्ति किन्तु केवलम् उपासनार्थमेव तदुक्तमस्ति अतः वस्तुतस्तु ब्रह्म अस्माकं मते अद्वितीयम् इति कृत्वा निर्गुणम् एव तत् भवति सगुणं ब्रह्म तु केवलम् उपासनार्थम् इति वयं वदामः। एवमेव तत्रापि यदा ब्रह्मा विष्णुमहेश्वरादीनां सगुणब्रह्मणां प्रतिपादनं कृतमस्ति खलु इति यदुक्तं तदपि एवम् एव वक्तव्यमस्ति। अत्र तदपि वस्तुतस्तु सगुणेश्वराः ये प्रतिपादिताः तेऽपि सगुणेश्वराः वस्तुतः निर्गुणाः एव। अत्र प्रसङ्गात् मया इदं वक्तव्यमस्ति अस्माकं मते ब्रह्मा विष्णुमहेश्वरः इत्येतेषां त्रयाणाम् अपि वस्तुतस्तु पारमार्थिकः भेदः नाङ्गीक्रियते किन्तु एकम् एव निर्गुणं ब्रह्म विष्णुः इति शब्देनापि उच्यते रुद्रः अथवा शिवः इति शब्देनापि उच्यते ब्रह्मा इति शब्देनापि उच्यते इति अवगन्तव्यं न वस्तुतस्तु एतेषां भेदः नास्ति इत्येतत् अवगन्तव्यमस्ति एतेषां वस्तुतः भेदः नास्ति इत्येतत् अवगन्तव्यमस्ति। तथा च अत्र वस्तुतस्तु एकम् एव निर्गुणं ब्रह्म तत् एकमेव निर्गुणं ब्रह्म अत्र परस्परभेदेन ज्ञायते इत्येव अस्माकं सिद्धान्तः वर्तते। तथा च निर्गुणम् एव ब्रह्म सगुणम् इति यत्र उच्यते तत्र सर्वत्रापि उपासनमात्रं विवक्षितमस्ति इति स्थितिः वर्तते। अस्तु अत्र प्रसङ्गात् एव अन्यः अपि विषयः मया वक्तव्यः अस्ति। इदानीं मया अत्र उक्तं पूर्वं जीवब्रह्मणोः ऐक्यम् अस्माभिः अङ्गीक्रियते एवमेव ब्रह्मेश्वराणां मध्येपि परस्परम् ऐक्यम् अङ्गीक्रियते इदं कथं स्यात् इति प्रश्नः उत्तिष्ठति। तस्य प्रश्नस्य इदं समाधानं वर्तते। पश्यतु अत्र वस्तुतस्तु जीवब्रह्मणोः ऐक्यम् एव परन्तु भेदेन प्रतीयते भेदेन अनुभूयते इति एतावन्मात्रं। कथम् इति चेत् पश्यतु उदाहरणेन इदं मया वक्तव्यमस्ति। आकाशम् इति एकम् अस्ति खलु आकाशं नाम अवकाशप्रदातृ आकाशं सर्वस्यापि वस्तुनः स्थित्यर्थम् आकाशम् अपेक्षितमस्ति तदेव अवकाशः अपेक्षितः अस्ति तत् प्रददाति तद् आकाशम् इति उच्यते। आकाशम् इति शब्दस्य मेघः इति अर्थः न स्वीकर्तव्यः किन्तु अवकाशप्रदातृ आकाशम्। इदानीं पश्यतु लोके आकाशं कियद् वर्तते इति पृष्टे वस्तुतस्तु आकाशम् एकमेव अस्ति खलु परन्तु आकाशम् एकमेव वस्तुतः अस्ति चेदपि अस्माभिः भेदेन व्यवहारः क्रियते। यदा इदानीम् अहम् अस्मिन् प्रकोष्ठे अस्मि यदा अस्मिन् प्रकोष्ठे अस्मि अत्र एकः आकाशः यदा बहिः एकः प्रकोष्ठः भवति सः अन्यः आकाशः अहं तस्मिन् प्रकोष्ठे नास्मि अहम् अस्मिन् प्रकोष्ठे अस्मि इति अहं वदामि खलु तत् कथम् अहं वदामि इति चेत् आकाशम् एकमपि एतादृशभित्तिचतुष्टयवशात् अहं किम् अवगच्छामि अयम् आकाशः अन्यः सः आकाशः अन्यः इत्येवम् अहम् अवगच्छामि। अतः मया अत्र भित्तिवशात् भेदः अनुभूयते। वस्तुतस्तु एकम् एव आकाशं चेदपि
भित्तिचतुष्टयवशात् अयम् अत्र अन्यः आकाशः बहिः अन्यः आकाशः इति मया अनुभूयते। तर्हि इदं भित्तिचतुष्टयमेव अस्माभिः किम् उच्यते? उपाधिः इति उच्यते। उपाधिः, उपाधिर्नाम कः? एकस्यापि वस्तुनः भेदज्ञानं यद्वशात् भवति सः उपाधिः इति उच्यते। वस्तुतस्तु आकाशम् एकं, तर्हि एकं वस्तु, एकस्यापि वस्तुनः आकाशस्य भेदज्ञानं जायते अस्माकम्। अस्मिन् प्रकोष्ठे आकाशः अन्यः, तस्मिन् प्रकोष्ठे आकाशः अन्यः इत्येवं रूपेण। अतः भित्तिचतुष्टयं किं करोति? एकस्यापि वस्तुनः भेदज्ञानं जनयति। अयं प्रकोष्ठः अन्यः, सः प्रकोष्ठः अन्यः इति भेदज्ञानं जनयति। तद्वदेव अत्र वस्तुतस्तु ब्रह्म एकमेव अस्ति, एकं वस्तु, परन्तु तत् भेदेन प्रतीयते। कथं भेदेन प्रतीयते? ईश्वरः एकः, जीवः अपरः इत्येवं रीत्या भेदेन प्रतीयते। उपाधिवशात् इति उच्यते। उपाधिवशात् इत्युक्ते ईश्वरस्य कश्चन उपाधिर्वर्तते, माया इति एका उपाधिः, जीवस्य अपरः उपाधिर्वर्तते, अन्तःकरणम् इति एकः उपाधिः। एतादृश उपाधिद्वयवशात् एकम् अपि ब्रह्म ईश्वरः जीवः इति प्रतीयते। वस्तुतस्तु अनयोः भेदो नास्ति, किन्तु औपाधिकभेदमात्रम्। अयमेव औपाधिकभेदः इति अस्माभिः उच्यते। भेदः इत्युक्ते इदं तद् न इति भेदः इति शब्देन उच्यते। ईश्वरः अन्यः, अहम् अन्यः इति अहं जानामि, परन्तु वस्तुतः तथा नास्ति। तत् उपाधिवशात् एव प्रतीयते। यथा अयं प्रकोष्ठः अन्यः, सः प्रकोष्ठः अन्यः, अत्र विद्यमानः आकाशः अन्यः, तत्र विद्यमानः आकाशः अन्यः इति अहं जानामि, परन्तु वस्तुतः तथा नास्ति। आकाशं तु एकमेव, भित्तिः यदा निर्मीयते तदानीं प्रकोष्ठभेदः आयाति। तद्वदेव वस्तुतस्तु ब्रह्म एकमेव, परन्तु उपाधिवशात् भेदेन तद् अस्माभिः ज्ञायते इति उच्यते। अतः जीवब्रह्मणोः ऐक्यं वस्तुतस्तु वर्तते, भेदः कथं प्रतीयते? उपाधिवशात्। एवमेव पश्यतु, सर्वेषां जीवानाम् ऐक्यम् अपि वस्तुतः वर्तते, परन्तु भेदः प्रतीयते खलु? तत् कुतः? उपाधिवशात्। इत्युक्ते अहं देवदत्तः अस्मि, सः यज्ञदत्तः अस्ति, अहम् अन्यस्य पुत्रः, सः अन्यस्य पुत्रः, तर्हि अहं भेदं जानामि, परन्तु सः भेदः वस्तुतः नास्ति। जीवानां परस्परं भेदः अपि कथं भवति? उपाधिवशात् इति वक्तव्यमस्ति। अतः जीवानां परस्परं भेदः अपि उपाधिवशादेव भवति। मम अन्यत् अन्तःकरणं वर्तते, तस्य अन्यत् अन्तःकरणं वर्तते। अन्तःकरणं नाम मनः। तर्हि मम मनः अन्यत्, तस्य मनः अन्यत्। अतः मनः इति उपाधिर्वर्तते खलु, तद्वशात् अस्माकं भेदः प्रतीयते इति वक्तव्यम् इति स्थितिः वर्तते। अतः तत्र जीवब्रह्मणोः परस्परं भेदः वस्तुतः नास्ति, जीवानाम् अपि परस्परं भेदः वस्तुतो नास्ति, किन्तु भेदः कथं प्रतीयते? उपाधिवशात् प्रतीयते, अनुभूयते। प्रतीयते नाम अनुभूयते, ज्ञायते इत्यर्थः। तद्वदेव विष्णोः, रुद्रस्य, ब्रह्मणश्च त्रिमूर्तिः इति शब्देन पुराणेषु प्रसिद्धाः खलु एतेषाम् अपि परस्परं भेदो नास्ति, किन्तु उपाधिवशादेव सः भेदः प्रतीयते। वस्तुतस्तु तत्र तेषां परस्परं भेदः नास्ति। विष्णुः अपि ईश्वरः, शिवः अपि ईश्वरः, ब्रह्मा अपि ईश्वरः वर्तते। एतेषां त्रयाणाम् अपि ईश्वराणां परस्परं भेदः उपाधिवशात्। कथं, कः उपाधिः अत्र वर्तते? प्रकोष्ठानां परस्परं भेदः कुतः? भित्तिचतुष्टयवशात्। जीवब्रह्मणोः कथं भेदः? माया अन्तःकरणवशात्। जीवानां परस्परं भेदः कथं? मनोभेदः वर्तते। तद्वत् ब्रह्म, जीव, विष्णु, रुद्र, ब्रह्मणां भेदः कथम् अस्ति इति प्रश्नस्य किम् उत्तरं दीयते वेदान्तिना? गुणवशात् भेदः वर्तते। मायायाः गुणवशात्। मायायाः गुणत्रयं वर्तते,
सत्त्वगुणः रजोगुणः तमोगुणः इति। यदा सत्त्वगुणः अस्माभिः स्वीक्रियते तदानीं तदेव स एव ईश्वरः विष्णुः इति शब्देन उच्यते। यदा रजोगुणः यदा स्वीक्रियते तदानीं ब्रह्मा इति शब्देन उच्यते। यदा तमोगुणः स्वीक्रियते तदानीं शिवः अथवा रुद्रः इति शब्देन उच्यते। इत्येवं रीत्या गुणभेदात् एव अथवा उपाधिभेदात् एव तत्रापि परस्परं भेदः अस्ति। अतः अस्माकं मते परस्परं रुद्रस्य शिवस्य विष्णोः ब्रह्मणश्च परस्परं पारमार्थिकभेदो नास्ति, किन्तु औपाधिकभेदमात्रम्। अतः परस्परम् अस्माभिः उच्चावचभावः नैव कर्तव्यः त्रिमूर्तिषु इत्येव अस्माकं सिद्धान्तः वर्तते। अतः एव खलु शङ्करभगवत्पादाः अपि यदा स्तोत्रं रचयन्ति तदानीं विष्णोः स्तुतिः यदा क्रियते तदानीं विष्णुः एव परमः ईश्वरः इति स्तूयते। शिवादिः विष्णोः स्तुतिं करोति, शिवादिना अपि विष्णुः स्तूयते इत्यादिकं तैः उच्यते। यदा शिवस्य स्तुतिः क्रियते भगवत्पादैः तदानीं विष्णुः शिवस्य स्तुतिं करोति, विष्णुनापि संसेव्यः अस्ति शिवः इति भगवत्पादेन उच्यते। तर्हि एवं रीत्या ब्रह्मविष्णु महेश्वराणां मध्ये परस्परम् उच्चावचभावः यः वर्तते अथवा उत्कर्ष अपकर्षभावः सः वस्तुतः नैव कर्तव्यः, वस्तुतः नास्ति इत्येव अस्माकं मतं। यतोहि शङ्करभगवत्पादैः एव स्तोत्राणि तथैव विरचितानि वर्तन्ते। अतः उपासनार्थम् अस्माभिः तत् कल्पयितुं शक्यते। यदि मम विष्णुं ध्यातुमेव मम मनः तथा प्रवर्तते चेत् अहं विष्णुः एव परमः इति चिन्तयामि, तदर्थं क्लेशः नास्ति। तस्मिन् अवसरे उपासना अवसरे तथा चिन्त्यते चेत् क्लेशः नास्ति। परन्तु पारमार्थिकं तत्त्वं सर्वदा मनसि स्थापनीयमस्ति यत् एकं निर्गुणम् अद्वितीयं चैतन्यम् एव वस्तुतः वर्तते। तत्रैव उपाधिभेदात् ईश्वरः यद् किं विष्णुः ब्रह्मा शिवः इति भेदः मया ध्यानार्थम् उपासनार्थं पूजार्थं मया कल्पितमस्ति, भेदः कल्पितः अस्ति। वस्तुतस्तु भेदो नास्ति इति पारमार्थिकं तत्त्वम् अवगत्य अनन्तरम् एकस्य कस्यचित् सगुणस्य ध्यानम् अस्माभिः कर्तुं शक्यते। शिवः एव महान् इति तथा तु ध्यातुं शक्यते इत्येव अस्माकं सम्प्रदायः वर्तते। अतः अयं सम्प्रदायः सम्यक् एवं रीत्या ज्ञातव्यं चेत् मया एतावत् पर्यन्तम् उक्ताः सर्वेपि अंशाः मनसि भवेयुः। यः शास्त्रं न पठति किन्तु केवलं स्तोत्रग्रन्थान् एव अवगन्तुम् इच्छति यः, तेनापि इमे सर्वेपि विषयाः मनसि स्थापनीयाः वर्तन्ते इत्येतदर्थम् अहम् इदं सर्वम् उक्तवान्। तथा च इदं मया उक्तं यत् भेदः वर्तते, भेदः औपाधिकभेदमात्रं, वस्तुतस्तु भेदो नास्ति इत्येतत्। तथा च इदानीं मया इमाः आशङ्काः निराकृताः वर्तन्ते। इतः परम् अत्र काचित् भ्रान्तिः अत्यन्तं, काश्चन भ्रान्तयः अत्यन्तं प्रसिद्धाः वर्तन्ते भगवत्पादस्य सिद्धान्तस्य उपरि। तासां भ्रान्तीनाम् अपि अत्यन्तं संक्षेपेण अहं निराकरणं करिष्यामि। अधिकां चर्चां तु न करोमि, परन्तु एवं वर्तते इत्येतत् सूचनामात्रम् अहं दास्यामि। इदमपि अवश्यम् अस्माभिरवगन्तव्यमस्ति, अन्यथा अस्माकं श्रद्धाविघातः कदाचित् स्यात्। अतः तादृश भगवत्पादकृतिषु अग्रे श्रद्धाविघातो मास्तु इत्येतदर्थम् अस्माकं ग्रन्थेषु विद्यमानानां कासाञ्चित् चर्चानां सङ्ग्रहमात्रम् अहं करोमि। तत्र मया इदम् अवगतमस्ति, बहूनाम् एवं भ्रान्तिः वर्तते। भगवत्पादैः कर्मानुष्ठानस्य तथा प्राधान्यं न दीयते इति केचन वदन्ति। तस्य किं कारणम् इति चेत् बहुत्र तैः कर्मणां निन्दा कृता वर्तते। इत्युक्ते कर्मणां निन्दा नाम कर्मणां ज्ञानसाधनत्वं नास्ति इति बहुत्र भगवत्पादैः उक्तम् अस्ति। तथा वचनानि द्रष्टुं शक्यन्ते। बहुत्र ज्ञानकर्मसमुच्चयवादः भगवत्पादैः निराकृतः अस्ति। इत्युक्ते मोक्षं प्रति किं कारणम् इति पृष्टे ज्ञानं कर्म च इति केचन वदन्ति। तेषां मतस्य निराकरणं भगवत्पादैः कृतं वर्तते। कर्म न मोक्षस्य साधनं किन्तु ब्रह्मज्ञानम् एव इति च भगवत्पादैः उक्तमस्ति। इदं द्वयं दृष्ट्वा बहवः
भ्रान्ताः वर्तन्ते यत् कर्मणां तथा प्राधान्यं नास्ति अस्माकं वेदान्तसिद्धान्ते ज्ञानस्यैव प्राधान्यं वर्तते अतः कर्मानुष्ठाने तथा आदरो न कर्तव्यः अतः कर्मानुष्ठानं सन्ध्यावन्दनादिकं तथा नित्यकर्म तथा न क्रियते चेदपि क्लेशः नास्ति यतोहि भगवत्पादैः एव उक्तमस्ति कर्मणां तथा मोक्षार्थं तथा उपयोगः नास्ति अतः अहं मोक्षम् इच्छामि चेत् सन्ध्यावन्दनादिकं मया परित्यक्तुं शक्यते सत्यकथनादिकं मया परित्यक्तुं शक्यते केवलं ज्ञानं सम्पादनीयम् इति एतावन्मात्रम् इति परन्तु तथा नास्ति भगवत्पादैः अपि इदम् उक्तमेव अस्ति नित्यानि कर्माणि न क्रियन्ते चेत् अवश्यं तत्र प्रत्यवायस्तु भवत्येव निषिद्धं कर्म तु नैव कर्तव्यं नित्यं कर्म अवश्यं कर्तव्यमस्ति भगवत्पादैः एतावन्मात्रम् उक्तं यदि इदं सर्वमपि फलाभिसन्धिं विना फलेच्छां विना यदि क्रियते तर्हि चित्तशुद्धिः जायते इति भगवत्पादैः उक्तमस्ति अन्तःकरणं शुद्धं भवति तेन ज्ञानम् उत्पद्यते ततः पश्चात् मोक्षः इत्येव भगवत्पादैः उक्तमस्ति तथा च कर्मणां कथञ्चित् न कोऽपि उपयोगः ब्रह्मज्ञाने इति तु भगवत्पादैः नोक्तं किन्तु साक्षात् उपयोगो नास्ति किन्तु चित्तशुद्धिसम्पादने एव उपयोगः वर्तते चित्तशुद्धौ लब्धायां पश्चात् ज्ञानम् उत्पद्यते पश्चात् मोक्षः इत्येव भगवत्पादानाम् आशयः वर्तते अतः कर्मानुष्ठानं न कर्तव्यं यः मोक्षमिच्छति तेन तु कर्मानुष्ठानं न कर्तव्यम् इत्यादिकं तु समीचीनं नास्ति किन्तु यः मोक्षमिच्छति तेन चित्तशुद्ध्यर्थं फलेच्छां विना कर्मानुष्ठानं कर्तव्यम् इत्येव तैः उक्तमस्ति अतः कर्मणां निन्दा अथवा कर्मानुष्ठानं नैव कर्तव्यम् इत्यादिकं तु तेषाम् आशयो नास्ति परन्तु बहूनाम् एवं भ्रान्तिः दृष्टा अस्ति अतः एतदर्थं मया इदमुक्तमस्ति अन्यत् अन्यः विषयः कः वक्तव्यः अस्ति इति चेत् भगवत्पादैः शास्त्रान्तराणां निन्दा कृता वर्तते इति श्रूयते यथा इदानीं भजगोविन्देव अस्माभिः द्रष्टुं शक्यते न हि रक्षति डुकृञ्यकरणे व्याकरणशास्त्रं न रक्षति यदा मोक्षः अपेक्षितश्चेत् शास्त्रं व्याकरणशास्त्रं नाम किमपि शास्त्रं न उपकरोति इत्येव खलु तस्य अर्थः शास्त्राध्ययनेन न कोऽपि उपयोगः मोक्षार्थं तु अस्माभिः केवलम् अन्यदेव शास्त्रं केवलम् उपनिषदेव पठनीया अथवा अन्यत् किमपि शास्त्रं न पठनीयम् इति शास्त्राणां निन्दा कृता वर्तते एवमेव शिवानन्दलहर्यादिग्रन्थेषु तर्कस्य इत्युक्ते तर्कशास्त्रस्य युक्तेः निराकरणं युक्तिविचारः न कर्तव्यः इति युक्तिविचारस्य निन्दा कृता वर्तते इत्यादिकं दृश्यते तद्दृष्ट्वा जनाः वदन्ति अतः वेदान्तशास्त्रमेव पठनीयं व्याकरणशास्त्रं वा न्यायशास्त्रं वा इत्यादिकं न पठनीयं तेषां युक्तिविचारो न कर्तव्यः वेदान्तश्चेत् तत्र युक्तिः नैव चिन्तनीया इत्यादिकं ते वदन्ति तदपि वस्तुतः सम्यक् नास्ति भगवत्पादैः एव बहुत्र एतेषां शास्त्राणां माहात्म्यमस्ति इति भगवत्पादैः एव उक्तमस्ति भगवत्पादैः एव तैत्तरीयोपनिषत् व्याख्यानावसरे उक्तं यैरिमे गुरुभिः पूर्वं पदवाक्यप्रमाणतः व्याख्याताः सर्ववेदान्ताः तान् नित्यं प्रणतोऽस्म्यहम् इत्येवं रीत्या इत्युक्ते ये पूर्वं मम गुरवः पदशास्त्रं वाक्यशास्त्रं प्रमाणशास्त्रं च ज्ञात्वा तानि शास्त्राणि उपयुज्य मम ये आचार्याः पूर्वाचार्याः ते उपनिषत् व्याख्यानं कृतवन्तः तेषां नमस्कारम् अहं करोमि इति भगवत्पादाः एव कथयन्ति तर्हि अत्र पदशास्त्रं नाम व्याकरणशास्त्रं वाक्यशास्त्रं नाम मीमांसाशास्त्रं प्रमाणशास्त्रं नाम युक्तिशास्त्रं न्यायशास्त्रम् इत्यर्थः तर्हि मम पूर्वे आचार्याः व्याकरणशास्त्रं न्यायशास्त्रं मीमांसाशास्त्रं स्वीकृत्य एव उपनिषदां व्याख्यानं मम आचार्याः कृतवन्तः इति भगवत्पादैः एव स्वयम् उक्तं किञ्च बहुत्र इतरेषु अपि स्थलेषु तर्कशास्त्रस्य युक्तिविचारस्य बहु प्राधान्यं वर्तते इति भगवत्पादैः बहुत्र उक्तमस्ति तेन अस्माभिः इदं ज्ञायते शास्त्रान्तराणां निन्दायां भगवत्पादानां तात्पर्यं नास्ति तत्र न हि निन्दान्यायेन तत्र स्तुतिः न हि निन्दान्यायः इति वर्तते इत्युक्ते अन्यस्य कस्यचित् स्तुतिः यदा क्रियते तदानीम् अन्यत् किञ्चित् अस्माभिः निन्द्यते इति लोके सः व्यवहारः अस्ति तत्र न हि निन्दान्यायः इति उच्यते तर्हि न हि निन्दान्यायेन तत्र केवलं ब्रह्मज्ञानस्य स्तुतिमात्रम् इत्युक्ते इदानीं भजगोविन्दे गोविन्दं भज इति यदा भगवत्पादाः वदन्ति तदानीं
तत्र गोविन्दभजनस्य स्तुतिः क्रियते तैः। तर्हि गोविन्दभजनस्य स्तुतिः करणकाले तत्र किञ्चित् व्याकरणशास्त्रं निन्द्यते इति एतावन्मात्रं। परन्तु तत्र व्याकरणशास्त्रनिन्दायां तात्पर्यं नास्ति भगवत्पादानां, किन्तु गोविन्दभजनम् अत्युत्कृष्टं कर्म तत् क्रियते चेत् चित्तशुद्धिर्भवति, तादृशचित्तशुद्ध्या ब्रह्मज्ञानं जायते, तेन मोक्षः भवति इत्येव भगवत्पादानाम् आशयः। अतः शास्त्रान्तरनिन्दायां भगवत्पादानां तात्पर्यं नास्ति इत्येतत् अवगन्तव्यमस्ति। अतः यथा कर्मणां निन्दा भगवत्पादैः न कृता, इत्युक्ते वेदविहितकर्मणां निन्दा भगवत्पादैः न कृता वर्तते, शास्त्रान्तरनिन्दा अपि भगवत्पादैः न कृता वर्तते, तात्पर्येण नैव कृता वर्तते इत्येतत् अवगन्तव्यमस्ति। तृतीयं तु वर्तते, अन्ये केचन एवमपि आक्षेपं कुर्वन्ति, अस्माकं शास्त्रे भक्तेः तथा प्राधान्यं नास्ति, किन्तु ब्रह्मज्ञानस्य ज्ञानस्यैव प्राधान्यं वर्तते इत्यपि केचन वदन्ति। परन्तु तदपि सम्यक् नास्ति। भक्तेः अत्यन्तं प्राधान्यं वर्तते अस्माकं मते। यद्यपि अस्माभिः एतावदेव उच्यते, अत्र भक्तिः साक्षात् मोक्षं प्रति कारणं नास्ति, मोक्षं प्रति साक्षात् कारणं तु ब्रह्मज्ञानमेव। भक्तिस्तु तत्र कथम् उपकरोति इति चेत् चित्तशुद्धिसम्पादनद्वारा भक्तिः अपि अपेक्षिता वर्तते। यदि भक्तेः प्राधान्यं यदि शङ्करभगवत्पादैः यदि नैव अङ्गीकृतं स्यात्, तर्हि तैः स्तोत्रग्रन्थानां रचनं नैव कृतं स्यात्। अतः अत्यन्तं भक्तिवर्धकानि एव स्तोत्राणि तैः विरचितानि वर्तन्ते इति अस्माकं सर्वेषां तद् अनुभवसिद्धं वर्तते। अतः अहम् अस्मिन् अवसरे संक्षेपेण एतावन्मात्रं वदामि। भक्तेः अपि बहु प्राधान्यम् अस्माकं शास्त्रे अस्ति, तस्य सम्यगेव निरूपणम् अस्माकं शास्त्रे क्रियते। तदर्थम् अनेके ग्रन्थाः अपि अस्माकम् अद्वैतवेदान्तग्रन्थाः अनेके वर्तन्ते भक्तेः प्राधान्यं तत् कथम् उपयुज्यते इत्येतत् प्रतिपादयितुं च। अतः भक्तिरपि अवश्यम् अपेक्षिता एव अस्ति। सूत्रभाष्ये अपि बहुत्र तद् अस्माभिः द्रष्टुं, सूत्रभाष्ये अनेकेषु ग्रन्थेषु च भक्तिः अवश्यम् अपेक्षिता इत्येतत् भगवत्पादानाम् अङ्गीकृतमस्ति इत्येतदपि अस्माभिः अवगन्तुं शक्यते। अतः भक्तेः तथा प्राधान्यं शङ्करभगवत्पादैः तथा प्राधान्यं न दीयते इति वादः अपि तथा समीचीनः नास्ति। परन्तु इदं तु अस्माभिरङ्गीक्रियते, केवला भक्तिः न मोक्षस्य साधनं, भक्तिस्तु चित्तशुद्धिं सम्पादयति इति एतावन्मात्रं। चित्तशुद्धिर्यदा लभ्यते तदानीं ब्रह्मज्ञानं लभ्यते, तेन मोक्षः इत्येव अस्माकं मतं वर्तते। अन्येषां केषाञ्चित् तु साक्षात् भक्त्या एव मोक्षः इति सिद्धान्तः वर्तते, तथा तु अस्माकं नास्ति। अतः अस्माकं मते अपि भक्तिस्तु अवश्यम् अपेक्षिता। चित्तशुद्धिसम्पादनाय अत्यन्तं प्राधान्यं तस्य वर्तते, तस्याः भक्तेः वर्तते इत्यपि अवगन्तव्यमस्ति। तथा च अहं चिन्तयामि, ये प्रमेयविशेषाः अत्यन्तं प्रधानाः वर्तन्ते, तेषां यथामति मया अत्र उपस्थापनं कृतमस्ति इति। अतः किञ्चित् वाक्यैः अहमत्र उपसंहारं कर्तुम् इच्छामि। तथा च एते प्रमेयविशेषाः सर्वैः अपि अस्माभिः मनसि स्थापनीयाः वर्तन्ते। यद्यपि अस्माभिः शास्त्रं न पठ्यते इति चिन्त्यते भवद्भिः, तथापि एते प्रमेयविशेषाः मनसि स्थापनीयाः, अन्यथा तत्र स्तोत्रग्रन्थानां सम्यक् आस्वादः न जायते। अतः ब्रह्म अद्वितीयं वर्तते। ब्रह्म अद्वितीयं चेत् ब्रह्म पारमार्थिकम् अवश्यं भवेत्, जगन्मिथ्या भवेत्, जीवब्रह्मणोः ऐक्यं भवेत्, सर्वात्मैक्यं च भवेत् इति अंशचतुष्टयं सर्वदा अपेक्षितमस्ति। जगन्मिथ्या इति प्रमेयविशेषचतुष्टयं सर्वदा मनसि स्थापनीयं वर्तते। तद्यदा अवगम्यते तदानीं तदुपरि आशङ्काद्वयं मया उक्तं। यदा क्षुत् भवति तदानीं भोजनं नैव कर्तव्यं खलु इति आक्षेपः कृतः। तत् अस्माभिरुक्तं सत्तात्रैविध्यम् अङ्गीकृत्य पारमार्थिकं, व्यावहारिकं, प्रातिभासिकम् इत्येवं त्रिविधसत्त्वम् अङ्गीकृत्य सः परिहारः कर्तव्यः इत्येतत् स्मर्तव्यमस्ति। एवमेव अत्र जीवब्रह्मणोः भेदः, जीवानां परस्परं भेदः, ब्रह्म विष्णु महेश्वराणां परस्परं भेदः, अयं सर्वोऽपि भेदः न पारमार्थिकः किन्तु औपाधिकभेदमात्रम् इत्येतत् अस्माभिरवगन्तव्यमस्ति। अतः शिवत्रिमूर्तिषु उच्चावचभावः पारमार्थिकः नैव वस्तुतः नास्ति।
पारमार्थिकः न भवेत्, केवलम् उपासनार्थं तथा अस्माभिः चिन्तयितुं शक्यते। वस्तुतस्तु तद् निर्गुणं चैतन्यमेव, विष्णुरपि शिवः अपि ब्रह्मा अपि इत्येतत् मनसि स्थापनीयं वर्तते। एवमेव कर्मणां निन्दा कुत्रापि भगवत्पादैः न कृता वर्तते। कर्मानुष्ठानं चित्तशुद्ध्यर्थं कर्तव्यं फलेच्छां विना इत्येव तैः उक्तमस्ति। शास्त्रान्तराणाम् अपि उपयोगो नास्ति, निन्दा कृता इति तैः नैव कुत्रापि उक्तमस्ति। तेषां वाक्यानां तथा तात्पर्यं नास्ति। शास्त्रान्तराणामपि उपयोगः अस्ति एव मोक्षाय इति अवगन्तव्यम्। एवमेव भक्तेः अपि तथा प्राधान्यं नास्ति, तथा प्राधान्यं शङ्करभगवत्पादैः तथा प्राधान्यं न दत्तम् इत्यपि वादः सम्यग् नास्ति। यतोहि अत्यन्तं भक्तिवर्धकाः ग्रन्थाः तैः विरचिताः एव सन्ति। भजगोविन्दादि ग्रन्थानां भक्तिवर्धकत्वम् अस्माकं स्वानुभवसिद्धम् एव अस्ति। तथा च अवश्यं इमे प्रमेयविशेषाः अस्माभिः मनसि स्थापनीयाः इति एतावदुक्त्वा अहम् अत्र मदीयात् अस्मात् वाग्व्यापारात् मया इदानीम् उपरम्यते इति उक्त्वा सर्वेषां कृते पुनः एकवारं मम सविनयं नमस्कारान् विनिवेद्य इदानीं मया अत्र स्थाप्यते। धन्यवादः। अन्ते मौण्टेन् हौस् संस्कृतकेन्द्रस्य कार्यकर्त्रीं मञ्जरी भगिनी धन्यवादसमर्पणार्थम् आह्वयामि। नमो नमः। सम्भाषणतः शास्त्रपर्यन्तम् इति संस्कृतभारत्याः ध्येयः अस्ति। आशास्महे यत् अद्यतनभाषणस्य विषयः सर्वेभ्यः संस्कृतभाषाप्रेमिभ्यः शास्त्रजिज्ञासुभ्यः च अरोचत इति। उपाध्यापकः श्रीमान् कार्तिकशर्ममहोदयः समयं स्वीकृत्य अस्मान् उत्तमरीत्या बोधितवान् इति मोदाय। एतेन वयं सर्वे अपि प्रेरणां प्राप्य इतोपि पठनं साधनां च अनुवर्तयितुं प्रयतामहि। महोदयाय अस्माकं सर्वेषां पक्षतः कार्तज्ञं निवेदयामि। सर्वेभ्यः दर्शकेभ्यः च धन्यवादान् समर्पयामि। एतस्मिन् कार्यक्रमे भागम् ऊढवद्भ्यः कार्यकर्तृभ्यः च धन्यवादान् समर्पयामि। अधुना शान्तिमन्त्रेण एतं कार्यक्रमं समापयामि। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्ति।